शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। दीपाराधना। दीपत्वं ब्रह्मरूपोऽसि ज्योतिषां प्रभुरव्यः सौभाग्यं देहि पुत्रांश्च सर्वान् कामाश्च देहि मे। स्त्रीलु स्वाहा बदलु नमः अनंడి। ओं केशवाय नमः, ओं नारायणाय नमः, ओं माधवाय नमः, ओं गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। उत्तिष्ठन्तु भूतपिशाचाः एतभूमिभारका एतेषमविरोधेन ब्रह्मकर्मसमारभे। प्राणायामम्। पूरकं कुम्भकं चैव रेचकं तदनन्तरं प्राणायाममिदं प्रोक्तं सर्वदेववशङ्करम्। संकल्पमु। मम उपात्तसमस्तदुरितक्षय द्वारा श्री वाराहि देवता प्रीत्यर्थं सर्वेषां गोत्रोद्भवानां जीवनां क्षेमस्थैर्यविजय अभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विध पुरुषार्थफलसिद्ध्यर्थं धनधान्यसमृद्ध्यर्थं इष्टकामार्थ्य सिद्ध्यर्थं अस्मिन् देशे गोवधनिषेधार्थं गोसंरक्षणार्थं सकललोककल्याणार्थं वेदसाम्प्रदायाभिवृद्ध्यर्थं धनकनकवस्तुवाहनादिसमृद्ध्यर्थं सर्वतोमुखाभिवृद्ध्यर्थं महाकाली महालक्ष्मी महासरस्वती स्वरूपवाराहि देवताम् उद्दिश्य यावच्छक्ति ध्यान आवाहनादि षोडशोपचार पूज्यां करिष्ये। घंटानादं चेस्तु आगमार्थं तु देवानां गमनार्थं तु राक्षसां कुरु घंटारवं तत्र देवताह्वानलाञ्छनम्। कलशाराधना। कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेद सामवेदो ह्यधर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुः समाश्रितः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। पूजाद्रव्याणि देवम् आत्मानं सम्प्रोक्ष्य। गणपतिपूजा। आदौ निर्विघ्न परिसमाप्त्यर्थं श्रीमहागणपतिपूज्यां करिष्ये। सुमुखैश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्ष फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्धपूर्वजः
षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा पूजादि सर्वकारेषु विघ्नस्तन्य न जायते। శ్రీమహాగణపతిప్రసాదం శిరసా గృహామి. ఈ క్రింది ప్రాణప్రతిష్ఠ మొదటి రోజు మాత్రమే చేయాలి, మిగతా రోజుల్లో చేయకూడదు. ప్రాణప్రతిష్ఠ. మేఘశ్యామరుచిరం మనోహరకుచాం నేత్రత్రయోద్భాసితాం కోలాస్యాం శశిరేఖరాం అచలితైః దంష్ట్రాతలైః శోభితాం బిభ్రాణాం స్వకరాంబుజై రసిలతాం చర్మాసి పాశం శృణీం వారాహీం అనుచింతయేత్ గిరివరా రూఢాం శుభలాంకృతీం సాంగాం సాయుధాం సహవాహనాం సశక్తిం పతిపుత్ర పరివార సమేతాం శ్రీవారాహీ మాతాం ఆవాహయామి స్థాపయామి పూజయామి. ప్రాణప్రతిష్ఠ ప్రక్రియ సమాప్తం. వారాహి షోడశోపచార పూజ. ధ్యానం. కృష్ణం వర్ణాం తు వారాహీం మహిషస్థానం మహోదరీం వరదాం దండినీం ఖడ్గం బిభత్రీం దక్షిణే కరే ఖేటపాత్రాభయాన్ వామే సుకరాస్య భుజామ్యహం. శ్రీవారాహి దైవ్య నమః ధ్యాయామి. ఆవాహనం. ఉగ్రరూపాం మహాదేవీం శత్రునాశనతత్పరాం త్రిశక్తిరూపిణీమంబాం వందేహం కార్యసిద్ధయే. శ్రీవారాహి దేవ్యై నమః ఆవాహయామి. ఆసనం. సూర్యాయుత నిభస్ఫూర్తే స్ఫురద్రత్న విభూషితే రత్నసింహాసనమిదం దండానాథాం ప్రగృహ్యతాం. శ్రీవారాహి దైవ్యై నమః ఆసనం సమర్పయామి. పాద్యం. సురాసురమహామౌళి మాలా మాణిక్యకాంతిభిః విరాజిత పద్మద్వంద్వే పాద్యం దేవీ దదామ్యహం. శ్రీవారాహి దేవ్యై నమః పాదయోపాద్యం సమర్పయామి. అర్ఘ్యం. పుష్పచందన దుర్వాది సంయుతం జాహ్నవీజలం శంఖగర్భస్థితం శుద్ధం గృహత్యాం సమయేశ్వరీ. శ్రీవారాహి దేవ్యై నమః హస్తయోః అర్ఘ్యం సమర్పయామి. ఆచమనీయం. పుణ్యో తీర్థోదకం చైవ విశుద్ధం శుద్ధిదం సదా గృహాణాచమనం దేవి రిపుసంహార తాండవీం. శ్రీవారాహి దేవ్యై నమః ఆచమనీయం సమర్పయామి. స్నానం. పయోదధిఘృతోపేతం శర్కరా మధు సంయుతం పంచామృతమిదం స్నానం గృహాణ సురపూజితే. శ్రీవారాహి దేవ్యై నమః పంచామృత స్నానం సమర్పయామి. తదనంతరం శుద్ధోదక స్నానం సమర్పయామి. స్నానాంతరం ఆచమనీయం సమర్పయామి. వస్త్రం. ధరణీ ధారణీ ధేనుర్ధరిత్రీ ధావనీధవా కృష్ణాంబరం ప్రయచ్ఛామి విద్యుత్ అంగజటాధరే. శ్రీవారాహి దేవ్యై నమః వస్త్రయుగ్మం సమర్పయామి. వస్త్రయుగ్మధారణాంతరం ఆచమనీయం సమర్పయామి. యజ్ఞోపవీతం. ऋग्यजुःसामरूपा च परा पौत्रिण्युदुम्बरा सौवर्णं यज्ञसूत्रन्ते ददामि परमेश्वरी.
श्रीवाराहिदेव्यै नमः। यज्ञोपवीतं समर्पयामि। गन्धम् कस्तूरीकुङ्कुमैर्युक्तं घनसारविमश्रितं मलयाचलसम्भूतं चन्दनं प्रतिगृह्यताम्। श्रीवाराहिदेव्यै नमः। श्रीगन्धान् धारयामि। हरिद्रा कुङ्कुमादिसुगन्ध द्रव्याणि समर्पयामि। पुष्पम् आभरणम् तुरीयवनसम्भूतं नानागुणमनोहरम् आनन्दसौरभं पुष्पं गृह्यतां परदेवताम्। श्रीवाराहिदेव्यै नमः। पुष्पाभरणानि समर्पयामि। अङ्गपूजा श्रीवाराह्यै नमः। पादौ पूजयामि। भक्तोपद्रवनाशिन्यै नमः। गुल्फौ पूजयामि। पीठात्मिकायै नमः। जानुनी पूजयामि। उन्मत्तभैरवाङ्कस्थायै ऊरुं पूजयामि। सिंहवाहनायै नमः। कटिं पूजयामि। नीलास्यायै नमः। नाभिं पूजयामि। पञ्चम्यै नमः। उदरं पूजयामि। परमेश्वरवल्लभायै नमः। हृदयं पूजयामि। घनस्तनसमोपेतायै नमः। स्तनौ पूजयामि। मुसलधारिण्यै नमः। भुजद्वयं पूजयामि। भक्तानाम् अभयप्रदायै नमः। कण्ठं पूजयामि। क्रोडानानै नमः। मुखं पूजयामि। सुनासिकायै नमः। नासिकां पूजयामि। कपिललोचनायै नमः। नेत्रे पूजयामि। चिन्तितार्थप्रदायिन्यै नमः। कर्णौ पूजयामि। अशुभवारिण्यै नमः। ललाटं पूजयामि। वाराहवदनायै नमः। शिरः पूजयामि। शत्रुनाशिन्यै नमः। सर्वाण्यङ्गानि पूजयामि। वाराहीस्तुति नमस्तो देवि वाराहि जयकारस्वरूपिणि जपित्वा भूमिरूपेण नमो भगवतः प्रिये जय क्रोडास्तु वाराहि देवि त्वां च समाम्यहं जय वाराहि विश्वेशि मुख्यवाराहि ते नमः मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः बाह्वौ स्तम्भकरी वन्दे चित्तस्तम्भिनि ते नमः चक्षुस्तम्भिनि त्वां मुख्य स्तम्भिनि ते नमो नमः जगत्स्तम्भिनि वन्दे त्वां जिह्वास्तम्भनकारिणी स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं शीघ्रं वश्यं च कुरते यज्ञे वाचात्मिके नमः चतुष्टाय रूपे त्वां शरणं सर्वदा भजे हुमात्मिके फट् रूपेण जय आद्यानने शिवे देहि मे सकलान् कामान् वाराही जगदीश्वरी नमस्तुभ्यं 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 नमो नमः अनुग्रहस्तुति किं दुष्करं त्वयि मनो विषयं गतायां किं दुर्लभं त्वयि विधा किं दुष्करं त्वयि मनो विषयं गतायां किं दुर्लभं त्वयि विधानुवदर्चितायां किं दुष्करं त्वयि सकृत् स्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम् धूपम्
वनस्पत्युद्भवै दिव्यै नानागन्धैः सुसंयुतम् आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। श्रीवाराहिदेव्यै नमः। धूपम् आघ्रापयामि। दीपम् जगच्चक्षुस्वरूपं च प्राणरक्षणकारणं प्रदीपं शुद्धरूपं च गृहत्यां परमेश्वरी। श्रीवाराहिदेव्यै नमः। दीपं समर्पयामि। दीपं दर्शयामि। नैवेद्यम् शर्करामधुसंयुक्तम् आज्यैदय्यधपूरितं गृहाण देवी नैवेद्यं भक्तोपद्रवनाशिनी। श्रीवाराहिदेव्यै नमः। नैवेद्यं समर्पयामि। ताम्बूलम् पूगीफलैश्च कर्पूरैराग्नवल्लीदलैरुत्यं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। श्रीवाराहिदेव्यै नमः। ताम्बूलं समर्पयामि। नीराजनम् नीराजनं समानितं कर्पूरेण समन्वितं तुभ्यं दास्यम्यहं देवी गृहेण हलधारिणी। सन्ततश्रीरस्तु समस्तमङ्गलानि भवन्तु। नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु। श्रीवाराहिदेव्यै नमः। कर्पूरनीराजनं समर्पयामि। मन्त्रपुष्पं नमस्कार। पञ्चमी दण्डनाथा च संकेता समयेश्वरी तथा समयसंकेता वाराही पौत्रिणी शिव। वार्ताळी च महासेना त्याज्ञा चक्रेश्वरी तथा अरिघ्रीभूमिरूपेण कुरु मे शत्रुनाशनम्। श्रीवाराहिदेव्यै नमः। सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि। आत्मप्रदक्षिणनमस्कारान् समर्पयामि। छत्रचामरगीतनृत्य आन्दोलिका अश्वारोहण गजारोहण समस्तराजोपचारान् मनसा समर्पयामि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरी यत्पूजितं मायादेवी परिपूर्णं तदस्तु ते। अनया यथाशक्ति पूजया च भगवती सर्वात्मिका श्रीवाराहिदेवता सुप्रसन्नः सुप्रीतो वरदो भवतु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषा। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ता सुखिनो भवन्तु। ఆఖరి రోజు ఉద్వాసన చెబుతూ सहस्रपरमादेवी शतमूला शताङ्कुर सर्वगं हरतु मे पापं दुर्वा दुःस्वप्ननाशिनी। जय देवी नमस्तुभ्यं जय भक्तवरप्रदे जय शङ्कर वामाङ्गी मङ्गले सर्वमङ्गले। श्रीवाराहिदेव्यै नमः। यथास्थानम् उद्वासयामि पुनरागमनाय च। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। दीपाराधना। दीपत्वं ब्रह्मरूपोऽसि ज्योतिषां प्रभुरव्यः सौभाग्यं देहि पुत्रांश्च सर्वान् कामाश्च देहि मे। स्त्रीलु स्वाहा बदलु नमः अनंడి। ओं केशवाय नमः। ओं नारायणाय नमः। ओं माधवाय नमः। ओं
विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः। उत्तिष्ठन्तु भूतपिशाचाः एतभूमिभारकाः एतेषमविरोधेन ब्रह्मकर्मसमारभे। प्राणायामम् पूरकं कुम्भकं चैव रेचकं तदनन्तरं प्राणायाममिदं प्रोक्तं सर्वदेववशङ्करम्। संकल्पमु मम उपात्तसमस्तदुरितक्षय द्वारा श्री वाराहि देवता प्रीत्यर्थं सर्वेषां गोत्रोद्भवानां जीवनां क्षेमस्थैर्यविजय अभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विध पुरुषार्थफलसिद्ध्यर्थं धनधान्यसमृद्ध्यर्थम् इष्टकामार्थ्य सिद्ध्यर्थम् अस्मिन् देशे गोवधनिषेधार्थं गोसंरक्षणार्थं सकललोककल्याणार्थं वेदसाम्प्रदायाभिवृद्ध्यर्थं धनकनकवस्तुवाहनादिसमृद्ध्यर्थं सर्वतोमुखाभिवृद्ध्यर्थं महाकाली महालक्ष्मी महासरस्वती स्वरूपवाराहि देवताम् उद्दिश्य यावच्छक्ति ध्यान आवाहनादि षोडशोपचारपूज्यां करिष्ये। घंटानादं चेस्तु आगमार्थं तु देवानां गमनार्थं तु राक्षसां कुरु घंटारवं तत्र देवताह्वानलाञ्छनम्। कलसाराधना कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेद सामवेदो ह्यधर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुः समाश्रितः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु पूजाद्रव्याणि देवम् आत्मानं सम्प्रोक्ष्य। गणपति पूजा आदौ निर्विघ्न परिसमाप्त्यर्थं श्रीमहागणपति पूज्यां करिष्ये। सुमुखैश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्ष फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्धपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा पूजादि सर्वकारेषु विघ्नस्तन्य न जायते। श्रीमहागणपति प्रसादं శిరసా గృహామి। ఈ క్రింది ప్రాణ ప్రతిష్ఠ మొదటి రోజు మాత్రమే చేయాలి, మిగతా రోజుల్లో చేయకూడదు. ప్రాణ ప్రతిష్ఠ మేఘశ్యామరుచిరం మనోహరకుచాం
नेत्रत्रयोद्भासितां कोलास्यां शशिरेखराम् अचलितैः दंष्ट्रातलैः शोभितां बिभ्राणां स्वकराम्बुजै रसिलतां चर्मासि पाशं सृणीं वाराहीम् अनुचिन्तयेत् गिरिवरा रूढां शुभलाङ्कृतिं साङ्गां सायुधां सहवाहनां सशक्तिं पतिपुत्रपरिवारसमेतां श्रीवाराही माताम् आवाहयामि स्थापयामि पूजयामि। प्राणप्रतिष्ठ प्रक्रिया समाप्तम्। वाराही षोडशोपचार पूजा। ध्यानं कृष्णं वर्णां तु वाराहीं महिषस्थानं महोदरीं वरदां दण्डिनीं खड्गं बिभत्रीं दक्षिणे करे खेटपात्राभयान् वामे सुकरास्य भुजाम्यहम्। श्रीवाराही दैव्य नमः ध्यायामि। आवाहनम् उग्ररूपां महादेवीं शत्रुनाशनतत्परां त्रिशक्तिरूपिणीमम्बां वन्देऽहं कार्यसिद्धये। श्रीवाराही देव्यै नमः आवाहयामि। आसनम् सूर्यायुत निभस्फूर्ते स्फुरद्रत्नविभूषिते रत्नसिंहासनमिदं दण्डानाथां प्रगृह्यताम्। श्रीवाराही दैव्यै नमः आसनं समर्पयामि। पाद्यम् सुरासुरमहामौळी माला माणिक्यकान्तिभिः विराजितपद्मद्वन्द्वे पाद्यं देवी ददाम्यहम्। श्रीवाराही देव्यै नमः पादयो पाद्यं समर्पयामि। अर्घ्यम् पुष्पचन्दनदुर्वादी संयुतं जाह्नवीजलं शङ्खगर्भस्थितं शुद्धं गृहत्यां समयेश्वरी। श्रीवाराही देव्यै नमः हस्तयोः अर्घ्यं समर्पयामि। आचमनीयम् पुण्यो तीर्थोदकं चैव विशुद्धं शुद्धिदं सदा गृहाणाचमनं देवी रिपुसंहारताण्डवीं। श्रीवाराही देव्यै नमः आचमनीयं समर्पयामि। स्नानम् पयोदधिघृतोपेतं शर्करामधुसंयुतं पञ्चामृतमिदं स्नानं गृहाणसुरपूजिते। श्रीवाराही देव्यै नमः पञ्चामृतस्नानं समर्पयामि। तदनन्तरं शुद्धोदकस्नानं समर्पयामि। स्नानान्तरम् आचमनीयं समर्पयामि। वस्त्रम् धरणी धारणी धेनुर्धरित्री धावनी धवा कृष्णाम्बरं प्रयच्छामि विद्युत् अङ्गजटाधरे। श्रीवाराही देव्यै नमः वस्त्रयुग्मं समर्पयामि। वस्त्रयुग्मधारणान्तरम् आचमनीयं समर्पयामि। यज्ञोपवीतम् ऋग्यजुःसामरूपा च परा पौत्रिण्युदुम्बरा सौवर्णं यज्ञसूत्रन्ते ददामि परमेश्वरी। श्रीवाराही देव्यै नमः यज्ञोपवीतं समर्पयामि। गन्धम् कस्तूरी कुङ्कुमैर्युक्तं घनसारविमश्रितं मलयाचलसम्भूतं चन्दनं प्रतिगृह्यताम्। श्रीवाराही देव्यै नमः श्रीगन्धान् धारयामि। हरिद्रा कुङ्कुमादिसुगन्ध द्रव्याणि समर्पयामि। पुष्पम् आभरणम् तुरीयवन
सम्भूतं नानागुणमनोहरम् आनन्दसौरभं पुष्पं गृह्यतां परदेवतां। श्रीवाराहिदेव्यै नमः। पुष्पाभरणानि समर्पयामि। अङ्गपूजा। श्रीवाराह्यै नमः। पादौ पूजयामि। भक्तोपद्रवनाशिन्यै नमः। गुल्फौ पूजयामि। पीठात्मिकायै नमः। जानुनी पूजयामि। उन्मत्तभैरवाङ्कस्थायै ऊरुं पूजयामि। सिंहवाहनायै नमः। कटिं पूजयामि। नीलास्यायै नमः। नाभिं पूजयामि। पञ्चम्यै नमः। उदरं पूजयामि। परमेश्वरवल्लभायै नमः। हृदयं पूजयामि। घनस्तनसमोपेतायै नमः। स्तनौ पूजयामि। मुसलधारिण्यै नमः। भुजद्वयं पूजयामि। भक्तानाम् अभयप्रदायै नमः। कण्ठं पूजयामि। क्रोडानानै नमः। मुखं पूजयामि। सुनासिकायै नमः। नासिकां पूजयामि। कपिललोचनायै नमः। नेत्रे पूजयामि। चिन्तितार्थप्रदायिन्यै नमः। कर्णौ पूजयामि। अशुभवारिण्यै नमः। ललाटं पूजयामि। वाराहवदनायै नमः। शिरः पूजयामि। शत्रुनाशिन्यै नमः। सर्वाण्यङ्गानि पूजयामि। वाराही स्तुति। नमस्तो देवी वाराही जयकारस्वरूपिणि। जपित्वा भूमिरूपेण नमो भगवतप्रिये। जय क्रोडास्तु वाराही देवी त्वां च समाम्यहं। जय वाराही विश्वेशि मुख्यवाराही ते नमः। मुख्यवाराही वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वौ स्तम्भकरी वन्दे चित्तस्तम्भिनि ते नमः। चक्षुस्तम्भिनि त्वां मुख्य स्तम्भिनि ते नमो नमः। जगत्स्तम्भिनि वन्दे त्वां जिह्वास्तम्भनकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरते यज्ञे वाचात्मिके नमः। ठः चतुष्टाय रूपे त्वां शरणं सर्वदा भजे। हुमात्मिके फट् रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराही जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। अनुग्रहस्तुति। किं दुष्करं त्वयि मनो विषयं गतायां। किं दुर्लभं त्वयि विधा। किं दुष्करं त्वयि मनो विषयं गतायां। किं दुर्लभं त्वयि विधानुवदर्चितायां। किं दुष्करं त्वयि सकृत् स्मृतिमागतायां। किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम्। धूपम्। वनस्पत्युद्भवै दिव्यै नानागन्धैः सुसंयुतम्। आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। श्रीवाराहिदेव्यै नमः। धूपम् आघ्रापयामि। दीपम्। जगच्चक्षुस्वरूपं च प्राणरक्षणकारणं। प्रदीपं शुद्धरूपं च गृहत्यां परमेश्वरी। श्रीवाराहिदेव्यै नमः। दीपं समर्पयामि। दीपं दर्शयामि। नैवेद्यम्।
शर्करा मधुसंयुक्तम् आज्यैदय्यधपूरितं गृहाण देवी नैवेद्यं भक्तोपद्रवनाशिनी। श्रीवाराहि देव्यै नमः। नैवेद्यं समर्पयामि। ताम्बूलं पूगीफलैश्च कर्पूरैराग्नवल्लीदलैरुत्यं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। श्रीवाराहि देव्यै नमः। ताम्बूलं समर्पयामि। नीराजनम् नीराजनं समानितं कर्पूरेण समन्वितं तुभ्यं दास्यम्यहं देवी गृहेण हलधारिणी। सन्ततश्रीरस्तु समस्तमङ्गलानि भवन्तु। नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु। श्रीवाराहि देव्यै नमः। कर्पूरनीराजनं समर्पयामि। मन्त्रपुष्पं नमस्कारः। पञ्चमी दण्डनाथा च संकेता समयेश्वरी तथा समयसंकेता वाराही पौत्रिणी शिव। वार्ताळी च महासेना ज्ञाज्ञा चक्रेश्वरी तथा अरिघ्रीभूमिरूपेण कुरु मे शत्रुनाशनम्। श्रीवाराहि देव्यै नमः। सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि। आत्मप्रदक्षिणनमस्कारान् समर्पयामि। छत्रचामरगीतनृत्य आन्दोलिका अश्वारोहण गजारोहण समस्तराजोपचारान् मनसा समर्पयामि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरी यत्पूजितं माया देवी परिपूर्णं तदस्तु ते। अनया यथाशक्ति पूजया च भगवती सर्वात्मिका। श्रीवाराहि देवता सुप्रसन्नः सुप्रीतो वरदो भवतु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषा। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ता सुखिनो भवन्तु। ఆఖరి రోజు ఉద్వాసన చెప్తూ सहस्रपरमादेवी शतमूला शताङ्कुर सर्वगं हरतु मे पापं दुर्वा दुःस्वप्ननाशिनी। जय देवी नमस्तुभ्यं जय भक्तवरप्रदे जय शङ्कर वामाङ्गी मङ्गले सर्वमङ्गले। श्रीवाराहि देव्यै नमः। यथास्थानम् उद्वासयामि पुनरागमनाय च। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। दीपाराधना। दीपत्वं ब्रह्मरूपोऽसि ज्योतिषां प्रभुरव्यः। सौभाग्यं देहि पुत्रांश्च सर्वान् कामाश्च देहि मे। स्त्रीलु स्वाहा बदलु नमः अनंడి। ओं केशवाय नमः। ओं नारायणाय नमः। ओं माधवाय नमः। ओं गोविन्दाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। संकर्षणाय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। अनिरुद्धाय नमः। पुरुषोत्तमाय नमः। अधोक्षजाय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः।
उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। उत्तिष्ठन्तु भूतपिशाचाः एतभूमिभारका, एते शमविरोधेन ब्रह्मकर्मसमारभे। प्राणायामम्। पूरकं कुम्भकं चैव रेचकं तदनन्तरं, प्राणायाममिदं प्रोक्तं सर्वदेववशङ्करम्। सङ्कल्पमु। मम उपात्तसमस्तदुरितक्षय द्वारा श्री वाराहि देवता प्रीत्यर्थं, सर्वेषां गोत्रोद्भवानां जीवनां क्षेमस्थैर्यविजय अभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं, धर्मार्थकाममोक्षचतुर्विध पुरुषार्थफलसिद्ध्यर्थं, धनधान्यसमृद्ध्यर्थं, इष्टकामार्थ्य सिद्ध्यर्थम्, अस्मिन् देशे गोवधनिषेधार्थं, गोसंरक्षणार्थं, सकललोककल्याणार्थं, वेदसाम्प्रदायाभिवृद्ध्यर्थं, धनकनकवस्तुवाहनादिसमृद्ध्यर्थं, सर्वतोमुखाभिवृद्ध्यर्थं, महाकाली महालक्ष्मी सरस्वती स्वरूपवाराहि देवताम् उद्दिश्य यावच्छक्ति ध्यान आवाहनादि षोडशोपचारपूज्यां करिष्ये। घण्टानादं चेस्तु आगमार्थं तु देवानां, गमनार्थं तु राक्षसां, कुरु घण्टारवं तत्र देवताह्वानलाञ्छनम्। कलशाराधना। कलशस्य मुखे विष्णुः, कण्ठे रुद्रः समाश्रितः, मूले तत्र स्थितो ब्रह्मा, मध्ये मातृगणाः स्मृताः, कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा, ऋग्वेदोऽथ यजुर्वेद सामवेदो ह्यधर्वणः, अङ्गैश्च सहिताः सर्वे कलशाम्बुः समाश्रितः, गङ्गे च यमुने चैव गोदावरी सरस्वती, नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। पूजाद्रव्याणि देवम् आत्मानं सम्प्रोक्ष्य। गणपति पूजा। आदौ निर्विघ्न परिसमाप्त्यर्थं श्रीमहागणपतिपूज्यां करिष्ये। सुमुखैश्चैकदन्तश्च कपिलो गजकर्णकः, लम्बोदरश्च विकटो विघ्नराजो गणाधिपः, धूमकेतुर्गणाध्यक्ष फालचन्द्रो गजाननः, वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्धपूर्वजः, षोडशैतानि नामानि यः पठेत् शृणुयादपि। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा, पूजादिसर्वकार्येषु विघ्नस्तन्य न जायते। శ్రీమహాగణపతిప్రసాదం శిరసా గృహామి. ఈ క్రింది ప్రాణ ప్రతిష్ఠ మొదటి రోజు మాత్రమే చేయాలి, మిగతా రోజుల్లో చేయకూడదు. ప్రాణ ప్రతిష్ఠ. మేఘశ్యామరుచిరం మనోహరకుచాం నేత్రత్రయోద్భాసితాం, కోలాస్యాం శశిరేఖరాం अचलितैः दंष्ट्रातलैः शोभितां, बिभ्राणां स्वकराम्बुजैः रसिलतां चर्मासि पाशं सृणीं, वाराहीम् अनुचिन्तयेत् गिरिवरा रूढां शुभलाङ्कृतिं, साङ्गां सायुधां सहवाहनां सशक्तिं पतिपुत्रपरिवारसमेतां, श्रीवाराही माताम् आवाहयामि
प्राणप्रतिष्ठप्रक्रिया समाप्तं। वाराहि षोडशोपचारपूजा। ध्यानं कृष्णं वर्णां तु वाराहीं महिषस्थानं महोदरीं वरदां दण्डिनीं खड्गं बिभत्रीं दक्षिणे करे खेटपात्राभयान् वामे सुकरास्य भुजाम्यहम्। श्रीवाराहि दैव्य नमः ध्यायामि। आवाहनम् उग्ररूपां महादेवीं शत्रुनाशनतत्परां त्रिशक्तिरूपिणीमम्बां वन्देऽहं कार्यसिद्धये। श्रीवाराहि देव्यै नमः आवाहयामि। आसनम् सूर्यायुतनिभस्फूर्ते स्फुरद्रत्नविभूषिते रत्नसिंहासनमिदं दण्डानाथां प्रगृह्यताम्। श्रीवाराहि दैव्यै नमः आसनं समर्पयामि। पाद्यम् सुरासुरमहामौळी माला माणिक्यकान्तिभिः विराजितपद्मद्वन्द्वे पाद्यं देवी ददाम्यहम्। श्रीवाराहि देव्यै नमः पादयोपाद्यं समर्पयामि। अर्घ्यम् पुष्पचन्दनदुर्वादी संयुतं जाह्नवीजलं शङ्खगर्भस्थितं शुद्धं गृहत्यां समयेश्वरी। श्रीवाराहि देव्यै नमः हस्तयोः अर्घ्यं समर्पयामि। आचमनीयम् पुण्यो तीर्थोदकं चैव विशुद्धं शुद्धिदं सदा गृहाणाचमनं देवी रिपुसंहारताण्डवीम्। श्रीवाराहि देव्यै नमः आचमनीयं समर्पयामि। स्नानम् पयोदधिघृतोपेतं शर्करामधुसंयुतं पञ्चामृतमिदं स्नानं गृहाणसुरपूजिते। श्रीवाराहि देव्यै नमः पञ्चामृतस्नानं समर्पयामि। तदनन्तरं शुद्धोदकस्नानं समर्पयामि। स्नानान्तरम् आचमनीयं समर्पयामि। वस्त्रम् धरणी धारणी धेनुर्धरित्री धावनी धवा कृष्णाम्बरं प्रयच्छामि विद्युत् अङ्गजटाधरे। श्रीवाराहि देव्यै नमः वस्त्रयुग्मं समर्पयामि। वस्त्रयुग्मधारणान्तरम् आचमनीयं समर्पयामि। यज्ञोपवीतम् ऋग्यजुःसामरूपा च परा पौत्रिण्युदुम्बरा सौवर्णं यज्ञसूत्रन्ते ददामि परमेश्वरी। श्रीवाराहि देव्यै नमः यज्ञोपवीतं समर्पयामि। गन्धम् कस्तूरी कुङ्कुमैर्युक्तं घनसारविमश्रितं मलयाचलसम्भूतं चन्दनं प्रतिगृह्यताम्। श्रीवाराहि देव्यै नमः श्रीगन्धान् धारयामि। हरिद्रा कुङ्कुमादिसुगन्ध द्रव्याणि समर्पयामि। पुष्पम् आभरणम् तुरीयवनसम्भूतं नानागुणमनोहरम् आनन्दसौरभं पुष्पं गृह्यतां परदेवताम्। श्रीवाराहि देव्यै नमः पुष्पाभरणानि समर्पयामि। अङ्गपूजा श्रीवाराह्यै नमः पादौ पूजयामि। भक्तोपद्रवनाशिन्यै नमः गुल्फौ पूजयामि। पीठात्मिकायै नमः जानुनी पूजयामि। उन्मत्तभैरवाङ्कस्थायै ऊरुं पूजयामि। सिंहवाहनायै नमः कटिं पूजयामि। नीलास्यायै नमः नाभिं पूजयामि।
पञ्चम्यै नमः उदरं पूजयामि। परमेश्वरवल्लभायै नमः हृदयं पूजयामि। घनस्तनसमोपेतायै नमः स्तनौ पूजयामि। मुसलधारिण्यै नमः भुजद्वयं पूजयामि। भक्तानाम् अभयप्रदायै नमः कण्ठं पूजयामि। क्रोडानानै नमः मुखं पूजयामि। सुनासिकायै नमः नासिकां पूजयामि। कपिललोचनायै नमः नेत्रे पूजयामि। चिन्तितार्थप्रदायिन्यै नमः कर्णौ पूजयामि। अशुभवारिण्यै नमः ललाटं पूजयामि। वाराहवदनायै नमः शिरः पूजयामि। शत्रुनाशिन्यै नमः सर्वाण्यङ्गानि पूजयामि। वाराही स्तुति। नमस्तो देवी वाराही जयकारस्वरूपिणि। जपित्वा भूमिरूपेण नमो भगवतप्रिये। जय क्रोडास्तु वाराही देवी त्वां च समाम्यहं। जय वाराही विश्वेशि मुख्यवाराही ते नमः। मुख्यवाराही वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वौ स्तम्भकरी वन्दे चित्तस्तम्भिनि ते नमः। चक्षुस्तम्भिनि त्वां मुख्य स्तम्भिनि ते नमो नमः। जगत्स्तम्भिनि वन्दे त्वां जिह्वास्तम्भनकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरते यज्ञे वाचात्मिके नमः। ठः चतुष्टाय रूपे त्वां शरणं सर्वदा भजे। हुमात्मिके फट् रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराही जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। अनुग्रहस्तुति। किं दुष्करं त्वयि मनो विषयं गतायां। किं दुर्लभं त्वयि विधा। किं दुष्करं त्वयि मनो विषयं गतायां। किं दुर्लभं त्वयि विधानुवदर्चितायां। किं दुष्करं त्वयि सकृत् स्मृतिमागतायां। किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम्। धूपम्। वनस्पत्युद्भवै दिव्यै नानागन्धैः सुसंयुतम्। आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। श्रीवाराही देव्यै नमः धूपम् आघ्रापयामि। दीपम्। जगच्चक्षुस्वरूपं च प्राणरक्षणकारणं। प्रदीपं शुद्धरूपं च गृहत्यां परमेश्वरी। श्रीवाराही देव्यै नमः दीपं समर्पयामि। दीपं दर्शयामि। नैवेद्यम्। शर्करामधुसंयुक्तम् आज्यैदय्यधपूरितं। गृहाण देवी नैवेद्यं भक्तोपद्रवनाशिनी। श्रीवाराही देव्यै नमः नैवेद्यं समर्पयामि। ताम्बूलम्। पूगीफलैश्च कर्पूरैराग्नवल्लीदलैरुत्यं। कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। श्रीवाराही देव्यै नमः ताम्बूलं समर्पयामि। नीराजनम्। नीराजनं समानितं कर्पूरेण समन्वितं। तुभ्यं
तुभ्यं दास्यम्यहं देवी गृहेण हलधारिणी। सन्ततश्रीरस्तु समस्तमङ्गलानि भवन्तु, नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु। श्रीवाराही देव्यै नमः। कर्पूरनीराजनं समर्पयामि। मन्त्रपुष्पं नमस्कारः। पञ्चमी दण्डनाथा च संकेता समयेश्वरी, तथा समयसंकेता वाराही पौत्रिणी शिव। वार्ताळी च महासेना त्याज्ञा चक्रेश्वरी, तथा अरिघ्रीभूमिरूपेण कुरु मे शत्रुनाशनम्। श्रीवाराही देव्यै नमः। सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि। आत्मप्रदक्षिणनमस्कारान् समर्पयामि। छत्रचामरगीतनृत्य आन्दोलिका अश्वारोहण गजारोहण समस्तराजोपचारान् मनसा समर्पयामि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरी, यत्पूजितं मायादेवी परिपूर्णं तदस्तु ते। अनया यथाशक्ति पूजया च भगवती सर्वात्मिका श्रीवाराही देवता सुप्रसन्नः सुप्रीतो वरदो भवतु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषा। गोब्राह्मणेभ्यः शुभमस्तु नित्यं, लोकाः समस्ताः सुखिनो भवन्तु। ఆఖరి రోజు ఉద్వాసన చెబుతూ सहस्रपरमादेवी शतमूला शताङ्कुर, सर्वगं हरतु मे पापं दुर्वा दुःस्वप्ननाशिनी। जय देवी नमस्तुभ्यं, जय भक्तवरप्रदे, जय शङ्कर वामाङ्गी, मङ्गले सर्वमङ्गले। श्रीवाराही देव्यै नमः। यथास्थानम् उद्वासयामि। पुनरागमना